सुप्रभातम आजिर पंचांग ओ अमृत वचन। सुप्रभातम्। अद्य दिवसस्य पञ्चाङ्गम्। अद्य श्री श्वेतवराहकल्पस्य वैवस्वतमन्वन्तरः द्वितीयपरार्धः उत्तरायणः ग्रीष्मऋतुः ज्येष्ठमलमासस्य कृष्णपक्षत्रयोदशी तिथिः सौरवासरश्च चुकाप्त 88,150 विक्रमसंवत् 83,200 जून् मासस्य त्रयोदशी तारिका। अद्य दिवसः सर्वेषां कृते मङ्गलमयं भवतु इति विभुपदारविन्दयोः विनम्रप्रार्थना। ଭଲ ମନ୍ଦ ବିଷୟରେ ନଥାଏ ତାହା ପୃଥକରେ, ତାହାଙ୍କୁ ଉଦାସୀନ କହି ତ୍ରିଗୁଣାଧୀନ ସେ ନୁହଁଇ।